पदन्यासक्रीडापरिचयमिवारब्धुमनसः स्खलन्दस्ते खेलं भवनकलहंसा न जहति अधस्तेषां शिक्षां सुभगमणिमञ्जीररणिदच्छलादाचक्षाणां चरणकमलं चारु चारुचरिते। गदास्ते मञ्जत्वं द्रुहिणहरिरुद्रेश्वरभृदः शिवः स्वच्छच्छाया घटितकपडप्रच्छदपडः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरिशृङ्गारो रस इव दृशां दुग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृषदुपलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रादुं शम्भोः जयति करुणाकाचिदरुणां कळङ्गः कस्तूरि रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैः मरतककरण्डं निबिडितम् अधस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्दः पुरमसि तदस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानाम सुलभा तथा ह्येदे शदमघमुखासिद्धिमतुलां तव द्वारोपान्दस्तिभिरणिमाद्याभिरमराः कळत्रं वैधात्रं कदि कदि भजन्ते न कवयः श्रियो देव्याः को वा न भवति पदिः कैरपिधनैः महादेवं हित्वा तव सति सदी नाम चरमे कुजाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयाम् तुरीया कापित्वं दुरधिगमनिसीमहिमा महामायाविशं भ्रमयसि परब्रह्ममहिषीं गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापित्वं दुरधिगमनिसीममहिमा महामायाविश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मादः कथयकलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलं प्रकृत्या मूकानाम् अपि च कविताकारणतया कदा धत्ते वाणीमुखकमलताम्बूलरसताम् सरस्वत्यालक्ष्म्या विधिहरिसपद्नो विहरते रथेःपादिव्रत्यं शिथिलयदि रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यम् रसयदिरसं त्वद्भजनवान् सरस्वत्यालक्ष्म्या विधिहरिसपत्नो विहरते रधेःपादिव्रत्यं चिथिलयदि रम्येण वपुषा चिरञ्जीवन्नेव क्षपिदपशुपाशव्यतिकरः परानन्दाभिख्यं रसयदिरसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासुदेश्चन्द्रोपलजलवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाभिः तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिः तव जननि वाजां स्तुतिरियं सर्वत्र देवी नाम सङ्गीर्तनं श्रीमहादेव श्रीमहादेव्यै